अथ वक्रतुण्डगणेशकवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः सक्थिनी पातु पाशभेत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधौ दैत्यदर्पः। एकदन्तोऽङ्घ्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैः दूर्वया पूज्य विघ्नपम्। राजा राजसुतो राज पत्नी मन्त्री कुलं चलम्। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अथ मन्त्रः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुम्। रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकम्। हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतम्। यं यं कामम् अभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः। भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। इति श्रीवक्रतुण्ड गणेशरक्षाकरस्तोत्रं सम्पूर्णम्।